क्रिकेट पटेला राजेश। ओम श्रीकृष्ण शरणं मम गोपिका जीवनस्मरणं गोविंदा गोविंदा सद्गुरुनाथ महाराज की जय। शुक्लांभरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये। नमो नमः सद्गुरुभ्यो नमो नमः। नमो नमः सद्गुरुभ्यो नमो नमः। सच्चिदानन्दरूपाय विश्वोत्पत्त्यादिहेतवे तापत्रय विनाशाय श्रीकृष्णाय वयं नुमः। यं प्रव्रजन्तमनुपेतमपेतकृत्यं द्वैपायनो विरहकातर आजुहाव पुत्रेति तन्मयतया तरवोऽभिनेदुः तं सर्वभूतहृदयं मुनिमानतोऽस्मि। यस्वानुभावमखिलश्रुतिसारमेकम् अध्यात्मदीपमतितीर्षतां तमोऽन्धं संसारिणां करुणयाः पुराणगुह्यं तं व्याससूनुमुपयामि गुरुं मुनीनां। योगीन्द्राय नमस्तस्मै शुकाय ब्रह्मरूपिणे संसारसर्पदष्टं यो विष्णुरातममुमुचते कालव्यालमुखग्रास त्रासनिर्नाशहेतवे श्रीमद्भागवतं शास्त्रं कलौकीरेण भाषितम् एतस्मादपरं किञ्चित् मनःशुद्ध्यै न विद्यते जन्मान्तरे भवेत् पुण्यं तदा भागवतं लभेत् ज्ञानवैराग्यसम्पूर्णान् हरिभक्तिपरायणान् पूर्वाचार्यातहं वन्दे सम्प्रदायप्रवर्तकान् भगवन्नाम साम्राज्ये लक्ष्मी सर्वस्वविग्रहं श्रीमद्बोधेन्द्रयोगीन्द्र देशिकेन्द्रम् उपास्महे। कलिकालोचितं धर्मं नाम संकीर्तनात्मकं निर्णेतुमवतीर्णं तं प्रेमिकं सद्गुरुं भजे। हरे रामेति कृष्णेति नाम संकीर्तनं सदा लोकक्षेमाय कुर्वन्तं प्रेमिकं सद्गुरुं भजे। जन्माद्यस्य यतोऽन्वयात् इतरतश्चातेष्वभिज्ञस्वराट् तेने ब्रह्महृदाय आदिकवये मुह्यन्ति यत्सूरयः तेजो वारिमृदां यथा विनिमयो यत्र त्रिसर्गो मृषा धाम्ना स्वेन सदा निरस्तकुहकं सत्यं परं धीमहि धर्मः प्रोज्झितकैतवोऽत्र परमो निर्मत्सराणां सतां वेद्यं वास्तवमत्र वस्तु शिवदं तापत्रयोन्मूलनं श्रीमद्भागवते महामुनिकृते किं वा परैरीश्वरः सद्यो हृद्यवरुध्यतेऽत्र कृतिभिः शुश्रूषिभिस्तत्क्षणात् निगमकल्पतरोर्गलितं फलं शुकमुखात् अमृतद्रवसंयुतं पिबत भागवतं रसमालयं मुहुरहो रसिका भुवि भावुकाः। नारायणं नमस्कृत्य नरं चैव नरोत्तमं देवीं सरस्वतीं व्यासं ततो जयमुदीरयेत्। श्रीमद्भागवताख्योऽयं प्रत्यक्षः कृष्ण एव हि स्वीकृतोऽसि मया नाथ मुख्यर्थं भवसागरे मनोरथो मदीयोऽयं सफलः सर्वदा त्वया निर्विघ्नेनैव कर्तव्यो दासोऽहं तव केशव। श्रीहरये नमः श्रीहरये नमः श्रीहरये नमः। गोपिका जीवन स्मरणं गोविंदा गोविंदा सद्गुरुनाथ महाराज की जय। Thank you everyone for joining on a Monday evening. I know it's hard with work and everything, so appreciate that. So we'll just keep this to 1 hour today, but we'll do a quick review. I think 10 from 19 to 36, and then the 11 from 1 to 18. So maybe Priya, Arun, can you do one half, and then I was thinking maybe let me see here. Yeah, Gopi G is not on, right? Okay, Srividya நீங்க பண்றீங்களா ஒரு half, or Vijaya can do நான் one? இன்னும் கேட்ச் அப் பண்ணும்பா. Okay, Vijaya, how about you? எது சொல்லுங்க இதுல இருந்து. Either you can do 10 from 19 to 36 or 11 from 1 to 18. Yeah, anything is fine. Priya, you go ahead for the first, whichever you want. कृष्णाय परब्रह्मणे नमः। अश्रूयन्ताशिषसत्याः तत्र द्विजोरिताः नानुरूपानुरूपाश्च
निर्गुणस्य गुणात्मनः द्विजेरिताः. You said द्विजोन, the first line. द्विजेरिताः. द्विजेरिताः अन्योन्यमासीत् सञ्जल्प उत्तमश्लोकचेतसां कौरवेन्द्रपुरस्त्रीणां सर्वश्रुतिमनोहरः स वैखिलायं पुरुषः पुरादनो य एक आसीदविशेष आत्मनि अग्रे गुणेभ्यो जगदात्मनीश्वरे निमीलितात्मन्निति सुप्तशक्तिषु स एव भूयो निजवीर्यचोदितां स्वजीवमायां प्रकृतिं तिसृक्षतीम् अनामरूपात्मनिरूपनामनि विदित्समानोऽनुससार शास्त्रकृत स वा अयं यत्पदमत्र सूरयो जितेन्द्रिया निर्जितमादरिस्वनः पश्यन्ति भक्त्युत्कलितामलात्मना नन्वेषसत्त्वं परिमार्तुमर्हति स वा अयं सख्यनुगीतसक्तो वेदेषु गुह्येषु च गुह्यवादिभिः य एक ईशो ईशो जगदात्मलीलया लीलया सुजत्यवत्यति न तत्र सज्जते यदास्य धर्मेण तमोदियो नृपाः जीवन्ति तत्रैष हि तत्त्वतः किल तत्ते भगं सत्यमृतं दयां यशो भवाय रूपाणि तदग्युगे युगे अहो अलं श्लाघ्यतमं यद्दोहो कुलमहो अलं पुण्यतमं महोर्वनं मदोर्वनं यदेश पुंसां वृषभश्रियः पतिः स्वजन्मना संक्रमणेन चाञ्चति अहो पदस्वर्यशसस्थिरस्तरी कुशस्थली पुण्ययशस्तरी भुवः पश्यन्ति नित्यं यदनुग्रहे स्थितं स्मितावलोकं स्वपतिं स्म यत्प्रजाः नूनं व्रतस्नानहुतादिनेश्वरः समर्चितो ह्यस्य गृहीतपाणिभिः पिबन्ति यासख्य धरामृतं मुहुः व्रजस्त्रियः सम्मुहुर्यदाशयाः या वीर्यशुल्केन हृता स्वयंवरे प्रमद्य चैद्यप्रमुखान् हि तुष्मिणः प्रद्युम्न साम्भाम्भ सुधादयोपराः याश्चाहृता भौमवदे सहस्रशः एताः परं स्त्रीत्वम् अपास्तपेशलं निरस्तशौचं पदसाधु कुर्वते यासां गृहात् पुष्करलोचनः पतिर्हि न जात्वपैत्या हृदिभिर्हृतिष्वन्. And the second line la patihi, right? You're already putting the visartva, that ir sound doesn't come there. Lochanah patihi. Patihi, okay. Ir varapradhu illaya? The ir and the ir, instead of the ir, the visarga comes. That's all. Yasam grihat pushkara lochana patihi. Yeah, that's it. Yeah. एवं विदागदन्तीनां सगिरः पुरयोषितां निरीक्षणेनाभिनन्दन् तस्मितेन ययौ हरिः अजातशत्रुहृतनां गोपीताय मधुद्विषः प्रेभ्य शङ्कितस्नेहात् प्रायुङ्क्त चतुरङ्गिणीम् अथ धूरा गदाङ्क्षौरिः कौरवान् विरहातुरान् तं निवर्त्य दृढं स्निग्धान् प्रायात्स्वनगरीं प्रियैः पुरुजाङ्गलपाञ्चालान् सुरसेनान् प्रयामुनान् ब्रह्मावर्तं कुरुक्षेत्रं मत्यान्तारस्वतानत. And the first line, sorry, first line is Shura Sena, long U, okay? Oh, sorry. Shura Sena, okay.
मृदन्वम् अतिक्रम्य मरुदन्वम् मरुदन्वम् अतिक्रम्य तौ वीराभीरयोः परान् आनर्तान् भार्गवोपागात् क्रान्तबाहो मनाग्विभुः तत्र तत्रत्यैः हरिप्रत्युद्यतार्हणः प्रायं देजे दिशं पश्चात् गविष्टोक्तां गतस्तदा इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां प्रथमस्कन्धे नैमिषीयोपाख्याने श्रीकृष्णद्वारकागमनं नाम दशमोऽध्यायः। कृष्णाय परब्रह्मणे नमः। श्री कृष्णाय परब्रह्मणे नमः। श्रीमद्भागवते प्रथमस्कन्ध अध एकादशोऽध्यायः। सूत उवाच आनर्तान् स उपप्रज्य स्फुरन्ताञ्च जनपदान् स्वहान् तत्मौतरवरं तेषां विषादं समयन्निव स उच्चकासे धवलोदरोधरोऽपि पुरुक्रमस्यातर शोणिमा तात्मायमानकरकञ्जसम्पूते यदाप्च शन्ते कलहंस उत्स्वनः तमुपसृत्य निनतं जगद्भयावहं प्रत्युत्ययु प्रजा सर्वाः भर्तृदर्शनलालसाः तत्रोपनितपलयो रवेर्दीपम् इवातृकृताः आत्मारामं पूर्णकामं निजलाभेन नित्यता प्रीत्युत्पुल्लमुखा प्रोगहुः हर्षकदया गिरा पितरं सुहृतम् अवितारम् इवार्पगाः அந்த ஃபர்ஸ்ட் லைன்ல புரோச்சுஹு ओके नदास्मतेन सदाङ्घ्रिपङ्कजं विरिञ्च वैरिञ्च सुरेन्द्रवन्दितं परायणं क्षेममिहच्च ताम्बरं न यत्र कालप्रभवेत् परप्रभुः भवायनस्त्वं भव विश्वभावन त्वमेव माता सुहृत्पदिपिता त्वं गुरुनः परं च दैवतं यस्यानुवृत्त्या कृतिनो बभूविम अहो सनाथा भवता स्म यद्वयं त्रैविष्टपानाम् अभिदूरदर्शनं प्रेमस्वमित स्निग्ध निरीक्षणाननं पश्येम रूपं तव सर्वसौभगम्. விஜய் அந்த செகண்ட் லைன் ஃபர்ஸ்ட் ஹாஃப் பிரேம ஸ்மித ஸ்னிக்த நிரீக்ஷணானனம் प्रेम स्मित स्निग्ध निरीक्षणाननं पश्य मे रूपं तव सर्वसौभगम् ह्यर्ह्यं भुजाक्ष पससार भो भवान् कुरुन्मधुन्वाद सुवृत्ति दृष्टया तत्राप्त कोटि प्रथम क्षणो भवेत् रविं विनाक्ष्णोर् इव नस्तवाच्युत. இந்த பிரதிமஹ செகண்ட் லைன்ல அந்த விசர்கம் மட்டும் யூ ஹேவ் டு சே இட் வெரி கிளியர்லி சோ கோட்டி பிரதிமஹ க்ஷணோ பவேத் ஓகே प्रतिमः क्षणो भवेत् ओके इति चोदीरिता वाचः प्रजानां भक्तवत्सलः शृण्वानोऽनुग्रहं दृष्ट्या विनन्वन् प्रावि सत्पुरीं विधन्वन् प्रावि सत्पुरीं मधुभोजदशार्हार्ह गुगुरान्तक वृष्णिभिः
आत्मतुल्यफलैर्गुप्तां नागैर्भोगवतीमिव सर्वर्तु सर्वविभव पुण्यवृषलताश्रमैः उद्यानो भवनारामैः वृतपद्माकरश्रियं गोपुरद्वारमार्गेषु हृदकौतुकतोरणां चित्रध्वज पताकाग्रैः अन्धस्प्रति हतातपां सम्मार्जितमहामार्ग प्राध्यापनक चत्वरां सिक्तां कन्दजलैरुक्तां फलपुष्पाक्षदाङ्कुरैः त्वारि गृहाणां च तदत्यक्षत फलेक्षुभिः अलङ्कृतां पूर्णकुम्भैः फलिभिर्धूपदीपकैः First line, the second half, dadyakshata. तद्यक्षत फलेक्षुभिः ओके निशम्य प्रेष्टमायान्तं वसुदेवो महामनाः अग्रूरशोक्रसेनश्च रामश्चाद्भुत विक्रमः प्रद्युम्नश्चारुधेष्णश्च साम्बोजाम्बवधी सुतः प्रहर्ष वेगोश्च शित शयनाशनभो अங்க प्रहर्ष वेगोश्च शित शयनासनभोजनाः Shita comes the halfway. Praharsha vegavocha shita shayanasana bhojanaha. ओके वारणेन्द्रं पुरस्कृत्य प्रहान्मनैश्च सुमङ्गलैः शङ्खदुर्यनिनादेन ब्रह्मघोषेण चात्रुताः प्रत्युच्चक्मूरधृष्टाः प्रणया कद सात्वसाः அது நான் தப்பா சொல்றேன் அந்த டியூன் That's okay. There's a third line that's there. So that's ओके very good. प्रत्युच्चक्मुरुतैर्दृष्टाः प्रणया गतसात्वसाः All right. Okay, so we'll continue with the rest of the thing. We'll at least finish 11 today, and then if we have time, we'll start the 12. Okay, we have about 40 minutes left. Let's split 2 anyways. Okay, so Srividya, you can be student first half, and then either maybe Jayashree or Sriram, one of you can be student in the first half. Yeah, okay, I'm here. Okay. So 19. So this one again, we already covered the meaning. This is a welcoming Krishna into Dwaraka. So the same thing that is happening, which we covered the meaning last time. So Vara Mukyasya Shatasho, comma, Yanais Tat Darshanotsukaha, Lasat Kundala Nirbhata, then put a plus, Kapola Vadanashriyaha. Vara Mukyasya Shatasho, Yanais Tat Darshanotsukaha, Lasat Kundala Nirbhata, Kapola Vadanashriyaha. वारमुख्याश्च शतशो यानैस्तदर्शनोत्सुकाः निर्भात कपोलवदनश्रियः वारमुख्याश्च शतशो यानैस्तदर्शनोत्सुकाः लसत्कुण्डलनिर्भात कपोलवदनश्रियः वारमुख्याश्च शदशो यानैस्तत्तदर्शनोत्सुकाः लसत्कुण्डलनिर्बाधकपोलवदनश्रियः वारमुख्याश्च शदशो यानैस्तत्तदर्शनोत्सुकाः लसत्कुण्डलनिर्बाधकपोलवदनश्रियः. In the first line, Yanais Tad Darshano, double da, so Tad Darshanotsukaha. Okay. Okay, clear, right? And the 2 das, Tad Darshanotsukaha. Nata. Yanis tat darshanotsukaha. Correct, yeah. You are adding an extra tha when you're saying the first time, so. Oh, okay. Darshanota
दर्शे ओके दर्शनोत् ओके दर्शनोत्सुकाः ओके नट नर्तक गन्धर्वाः सूत मागध वन्दिनः गायन्ति चोत्तमश्लोक put a plus चरितान्यद्भुतानि च, that's one word, चरितानि अद्भुतानि, that combines become चरितान्यद्भुतानि. नटनर्तकगन्धर्वाः सूतमागधवन्दिनः गायन्ति चोत्तमश्लोकचरितान्यद्भुतानि च. नटनर्तकगन्धर्वाः सूतमागधवन्दिनः गायन्ति चरितान्यद्भुतानि च. नटनर्तकगन्धर्वाः सूतमागधवन्दिनः गायन्ति चोत्तमश्लोकचरितान्यद्भुतानि च. नटनर्तकगन्धर्वाः सूतमागधवन्दिनः गायन्ति चोत्तमश्लोकचरितान् यत्पुदानि च. गन्धर्वाः सूतमागधवन्दिनः गायन्ति चोत्तमश्लोकचरितान् यत्पुदानि च. भगवान् तत्र बन्धूनां पौराणाम् अनुवर्तिनां, you can break it that ma, पौराणाम् अनुवर्तिनां यथा विद्युपसंगम्य सर्वेषां मानमादधे. भगवांस्तत्र बन्धूनां पौराणाम् अनुवर्तिनां यथा विद्युपसंगम्य सर्वेषां मानमादधे. भगवांस्तत्र बन्धूनां पौराणामनुवर्तिनां यथा विद्युपसंगम्य सर्वेषां मानमादधे. भगवांस्तत्र बन्धूनां पौराणामनुवर्तिनां यथा विद्युपसंगम्य सर्वेषां मानमादधे. भगवांस्तत्र बन्धूनां पौराणाम् अनुवर्तिनां यदा विद्युपसंगम्य सर्वेषां मानमादते. भगवांस्तत्र बन्धूनां पौराणाम् अनुवर्तिनां यदा विद्युपसंगम्य सर्वेषां मानमादते. प्रह्वाभिवादनाश्लेष, cannot break this word, so प्रह्वाभिवादनाश्लेष put a plus kara sparsha स्मितेक्षणैः, that line is together, आश्वास्य चाश्वपाकेभ्यो वैरश्चाभिमतैर्, this is ish and a cha, so वैरश्चाभिमतैर् विभुः. प्रह्वाभिवादनाश्लेषकरस्पर्शस्मितेक्षणैः आश्वास्य चाश्वपाकेभ्यो वैरश्चाभिमतैर्विभुः. प्रह्वाभिवादानश्लेषकरस्पर्शस्मितेक्षणैः आश्वासचाश्वपाकेभ्यो वरैश्चाभिमतैर्विभुः. प्रह्वाभिवादनाश्लेषकरस्पर्शस्मितेक्षणैः आश्वासचाश्वपाकेभ्यो वरश्चाभिमतैर्विभुः. वरैश्चाभिमतैर्विभुः. வைரை வருமா வரை வருமா? Varai, I think I said varai by mistake. It's the I comes on the ra only. Varaishchabhimater. ब्रह्वाभिवादनाश्लेक करस्पर्शस्मितेक्षणैः आश्वास्य शाश्वभागेभ्यो वरैश्चाभिमतैर्विभुः. प्रह्वाभिवादनाश्लेषकरस्पर्शस्मितेक्षणैः आश्वास्य शाश्वभागेभ्यो वरैश्चाभिमतैर्विभुः.
स्वयं च गुरुभिर्विप्रैः कमा सदारैस्तविरैरपि आशीर्भिर, so 2 ears, okay, आशीर्भिर युज्य मानोन्यैहि, so after that मानोन्यैहि put a visarga comma. Next line, next word on top of that va, there is a ir that goes away. Vandibish chavishat puram. Swayam cha gurubhir vipraihi sadaraistavirayrapi आशीर्भिर युज्यमानोन्यैहि वन्दिभिश् चाविशत् पुरम्. स्वयं च गुरुभिर्विप्रैः सदारैस्तविरैरपि आशीर्भिर्युज्यमानोन्यैः वन्दिभिश्चाविशत्पुरम्. स्वयं च गुरुभिर्विप्रैः स्तविरैरपि आशीर्भिर्युज्यमानोन्यैः वन्दिभिश्चाविशत्पुरम्. स्वयं च गुरुभिर्विप्रैः सदारैस्तविरैरपि आशीर्भिर्युज्यमानोन्यैः वन्दिभिश्चाविशत्पुरम्. स्वयं च गुरुभिर्विप्रैः सदारैस्तविरैरपि आशीर्भिर्युज्यमानोन्यैः वन्दिभिश्चाविशत्पुरम्. Ashir, and the she kapram is a ir sound again. Ashir. आशीर्भिर्. Yeah. Okay, 2 ir sound there. Rajamargam gate krishne, comma, dvarakayah kulastriyah. The next one is a little bit of a tongue twister. Harnyan yaruruhur. That's one word. So the ir comes after the ha letter, okay? Harnyan yaruruhur vipra, comma, tadikshana mahotsavaha. ராஜேஷ், இங்க வந்து என்னோட பேப்பர்ல விப்ராஹான்னு கொடுத்திருக்கு, விப்ரன்னு மாத்திக்கணுமா? Just change to vipra. That's what I have it. So, vipra. Rajamargam gate krishne dvarakayah kulastriyah harmyan yaruruhur vipra tadikshana mahotsavaha. राजमार्गं गते कृष्णे द्वारकायाः कुलस्त्रियः हर्म्याण्यारुरुहुर्विप्र तदीक्षणमहोत्सवाः. राजमार्गं गते कृष्णे द्वारकायाः कुलस्त्रियः हर्म्याण्यारुरुहुर्विप्र तदीक्षणमहोत्सवाः. राजमार्गं गदे कृष्णे द्वारकायाः कुलस्त्रियः हर्म्यान् यारुरुहुर्विप्र तदीक्षणमहोत्सवाः. राजमार्गं गदे कृष्णे द्वारकायाः कुलस्त्रियः हर्म्यान् यारुरुहुर्विप्र तदीक्षणमहोत्सवाः. Rajesh, is it Vipra or Vipra? Vipra. Dirgham is not there. No, it's not there. Yeah, just vipra. Aruruhur vipra. Okay, thank you. Nityam niriksha mananam, comma, yadapi dwara kaukasam, naiva tripyanti hi drishaha, comma, shriyo dhamangam achyutam. You can break it that ma, dhamangam achyutam. Nityam nirikshamananam yadapi dwara kaukasam naiva tripyanti hi drishaha shriyo dhamangam achyutam. नित्यं निरीक्षमाणानां यदपि द्वारकौकसां नैव तृप्यन्ति हीदृशः श्रियो धामाङ्गमच्युतं. नित्यं निरीक्षमाणानां यदपि द्वारकौकसां नैव तृप्यन्ति हीदृशः श्रियो धामाङ्गमच्युतं. ராஜேஷ், அது நைவ திருப்தியா நாதா இருக்கு, நை இல்ல எங்களுதுல. நைவ.
na eva tripyanti. So naiva. नित्यं निरीक्षमाणानां यदपि द्वारगौगसां नैव तृप्त्यन्ति हृदृशः श्रियो दामाङ्गम् अच्युतम् नित्यं निरीक्षमाणानां यदपि द्वारगौगसां नैव तृप्त्यन्ति हृदृशः श्रियो दामाङ्गम् अच्युतम् Naiva, that is saying naiva tripyanti, tripti. So they are not getting satisfied by looking at Krishna. Like after Krishna has come back, all these people, it talks about all the people who are lined up, right? And then Krishna is coming through the Raja Margam and all this stuff, and Kulastriyaha, everybody seeing him. And then saying naiva tripyanti hidrishaha, saying they are not getting satisfied by continuing to look at him. So that's where the tripti and the na eva tripyanti. So Shriyo nivaso yasyoraha, panapatram mukam drisham bahavo loka palanam, saranganam padambujam. Shriyo nivaso yasyoraha panapatram mukam drisham bahavo loka palanam saranganam padambujam. Mute sorry, mute la சொல்லிட்டு இருக்கேன் sorry. श्रियो निवासो यस्योरः पानपात्रं मुखं दृशां बाहवो लोकपालानां सारंगाणां पदाम्बुजं श्रियो निवासो यस्योरः पानपात्रं मुखं दृशां बाहवो लोकपालानां सारंगाणां पदाम्बुजम् श्रियो निवासो यस्योरः पानपात्रं मुखं दृशां बाहवो लोकपालानां शारङ्गाणां पदाम्बुजं श्रियो निवासो यस्योरः पानपात्रं मुखं दृशां बाहवो लोकपालानां शारङ्गाणां पदाम्बुजम् Sitatapatra Vyajanair upaskritah. You can break it the true if you want. Vyajanair upaskritah, Prasuna Varshair Abhivarshitah is easy to break at the tra. So Varshair Abhivarshitah Pati Pishanga Vasa Vanamalaya Bhabau, Ghano Yatar. So Yatar Kodupa Chapa Vaidyutaihi. सिद्धातपत्रव्यजनैरुपस्कृतः प्रसूनवर्षैरभिवर्षितः पति पिशङ्गवासा वनमालया भभौ घनो यतार्कोडुपचापवैद्युतैः सितातपत्रव्यजनैरुपस्कृतः प्रसूनवर्षैरभिवर्षितः पति पिशङ्गवासा वनमाल्य बभौ घनो यतार्कोडुपचाप वैद्युतैः. On the second line, Vanamalaya, I think you said Malya, full lad, Vanamalaya. Okay. सीतातपत्रव्यजनैरुपस्कृतः प्रसूनवर्षैरभिवर्षितः पति पिशङ्गवासा वनमालया बभौ घनो यतार्कोडुपचाप वैद्युतैः. सिदादपत्रवजनैरुपस्कृतः प्रसूनवर्षैरभिवर्षितः पति पिशङ्गवासा वनमालया बभौ घनो यतार्कोडुपचापवैद्युतैः. Actually, on the second line, Vasa. Sha, you're saying it's Vasa. Vasa. Yeah, correct. सिदादपत्रवजनैरुपस्कृतः प्रसूनवर्षैरभिवर्षितः पति पिशङ्गवासा वनमालया बभौ घनो यतार्कोडुपचापवैद्युतैः. Maybe you said Vasha. Vasa, yeah. Sa sound, yeah. Pravishtastu griham pitroho, Parishvaktas swamatrubihi
भवन्ते शिरसा सप्त कॉमा देवकी प्रमुखा मुदा प्रविष्टस्तु गृहं पित्रोः परिष्वक्तस्वमातृभिः भवन्ते शिरसा सप्त देवकी प्रमुखा मुदा प्रविष्टस्तु गृहं पित्रोः परिष्वक्तस्वमातृभिः ववन्दे शिरसा सप्त देवकी प्रमुखा मुदा प्रविष्टस्तु गृहं पित्रोः प्रविष्वक्तस्वमातृभिः ववन्दे शिरसा सप्त देवकी प्रमुखा मुदा. फर्स्ट लाइन परिष्वक्तस् ओके तपा சொல்றேன். प्रविष्टस्तु गृहं पित्रोः परिष्वक्तस्वमातृभिः भवन्ति शिरसा सप्त देवकी प्रमुखा मुदा प्रविष्टस्तु गृहं पित्रोः परिष्वक्तस्वमातृभिः भवन्ति शिरसा सप्त देवकी प्रमुखा मुदा. Again, and the sapta sa sound. सप्त Ta putram ankam aropya. If you want to break it, you can break it the 2 mass. Putram ankam aropya, comma sneha snuta payodharaha harsha vihvalitatmanaha, comma sishi chur. So si chu sishi chur netrajair jalaihi. ताः पुत्रमङ्कमारोप्य स्नेहस्नुतपयोधराः हर्षविह्वलितात्मानः शिशिचुर्नेत्रजैर्जलैः. ताः पुत्रमङ्गमारोप्य स्नेहस्नुतपयोधराः हर्षविह्वलितात्मनः शिशिचुर्नेत्रजैर्जलैः. ताः पुत्रमङ्गमारोप्य स्नेहस्नुतपयोधराः हर्षविह्वलितात्मनः शिशिचुर्नेत्रजैर्जलैः. Second line before the comma, tat manah. Manah, okay. ताः पुत्रमङ्गमारोप्य स्नेहस्नुतपयोधराः हर्षविह्वलितात्मनाः शिशिशुर्नेत्रजैर्जलैः. Indentation the last before the comma, vihvalitatmanah. Okay. ताः पुत्रम् अङ्गमारोप्य स्नेहस्नुतपयोधराः हर्षविह्वलितात्मनाः Manah. Oh, हर्षविह्वलितात्मानः, correct? Correct. हर्षविह्वलितात्मानः शिशिशुर्नेत्रजैर्जलैः. Okay, so we just switch. We have 20 minutes left. Amuchichi, you can be a student, and then Revati, you can be a student. Atha vishat swabhavanam, comma sarva kamam anuttamam prasada yatra patninam, comma sahasrani cha shodasha. Atha vishat swabhavanam sarva kamam anuttamam prasada yatra patninam sahasrani cha shodasha. Rajesh, is it prasada or prasada? Prasada. Prasada. Atha vishat swabhavanam sarvakamamanutthamam prasada yatra patninam sahasrani cha shodasha. Atha vishat swabhavanam sarvakamamanutthamam prasada yatra patninam sahasrani cha shodasha. अदाविसत्स्वभवनं सर्वकामम् अनुत्तमं प्रसादायत्र पत्नीनां सहस्राणि च षोडश. Revati, second line, first word, prasada. Prasada, yeah. अदाविसत्स्वभवनं सर्वकामम् अनुत्तमं प्रासादायत्र पत्नीनां सहस्राणि च षोडश. Patnyaf patim proshya grihanupagatam
comma विलोक्य संजात मनो महोत्सवाः उत्तस्तुर आरात् सहसासनाशयात्. So that word is together. उत्तस्तुर आरात् सहसासनाशयात्, comma साकं व्रतै व्रीडित लोचनाननाः. पत्न्यः पतिं प्रोष्य गृहानुपागतं विलोक्य संजातमनो महोत्सवाः उत्तस्तुरारात् सहसासनाशयात् साकं व्रतैर्व्रीडितलोचनाननाः. पत्न्यः पतिं प्रोष्य गृहानुपागतं विलोक्य संजातमनो महोत्सवाः उत्तस्तुरारात् सहसासनाशयात् साकं व्रतैर्व्रीडितलोचनाननाः. पत्न्यः पतिं प्रोष्य गृहानुपागतं विलोक्य संजातमनो महोत्सवाः उत्तस्तुरारात् सहसासनाशयात् साकं व्रतैर्व्रीडितलोचनाननाः. पत्न्यपदिं प्रोष्य गृहानुपागतं विलोक्य सञ्जातमनो महोत्सवाः उत्तस्तुरारात् सहसासनाशयात् साकं व्रतैर्व्रीडितलोचनाननाः. Last word व्रतैर्व्रीडित. व्रतैर्व्रीडित. The first one எப்படி சொல்லணும்? पत्न्यः पतिं. पत्न्यः. Okay. पत्न्यः पतिं प्रोक्षय गृहानुबाहतं विलोक्य सञ्जातमनो महोत्सवाः उत्तस्तुरारात् सहसासनाशयात् साकं व्रतैर्व्रीडितलोचनाननाः. व्रीडित. ओ व्रीडित. साकं व्रतैर्व्रीडित. short d. Okay. साकं व्रतैर्व्रीडित. साकं व्रतैर्व्रीडितलोचनाननाः. तमात्मजैर् दृष्टिभिर् अंतरात्मना. You can break it ra. दृष्टिभिर् अंतरात्मना, comma दुरंत भावाः परिरेबिरे पतिं निरुद्धम अप्यास्त्र वदंबु. You can break it that ma. निरुद्धम अप्यास्त्र वदंबु नेत्रयोः. So visarga and comma there. Next line on that V there is a ir that goes away. Vilajjatinam भृगु वर्य वैक्लवात्. तमात्मजै दृष्टिभिरन्तरात्मना दुरंत भावाः परिरेभिरे पतिं निरुद्धमप्यास्त्रवदंबु नेत्रयोः विलज्जतीनां भृगुवर्य वैक्लवात्. तमात्मजैर्दृष्टिभिरन्तरात्मना दुरन्तभावाः परिरेभिरे पतिं निरुद्धमप्यास्रवदम्बुनेत्रयोः विलज्जतीनां भृगुवर्यवैक्लवात्. तमात्मजैर्दृष्टिभिरन्तरात्मना दुरन्तभावाः परिरेभिरे पतिं निरुद्धमप्यास्रवदम्बुनेत्रयोः विलज्जतीनां भृगुवर्यवैक्लवात्. तमात्मजैर्दृष्टिभिरन्तरात्मना तुरन्तभावा परिरेबिरे पतिं निरुद्धम् अभ्यास्रवत्तम्बुनेत्रयोः विलज्जतीनां भृगुवर्यवैक्लवात्. तमात्मजैर्दृष्टिभिरन्तरात्मना तुरन्तभावा परिरेबिरे पतिं निरुद्धम् अभ्यास्रवत्तम्बुनेत्रयोः विलज्जतीनां भृगुवर्यवैक्लवात्. यद्यप्यसौ पार्श्वगतो रहो गतः. Remove that is, put a visarga comma. तथापि तस्यांग्रि युगं नवं नवं पदे पदेका विरमेत तत् पदात्. So you'll have a ich. So remove that ich, put a it because you're going to pause there. tat padat, comma chalapi yachrirna. So chra sound. यच् जहाति कर्हिचित्. यद्यप्यसौ पार्श्वगतो रहो गतः
तथापि तस्याङ्घ्रियुगं नवं नवं पदे पदे का विरमेत तत्पदात् चलापि यच्छ्रीर्न जहाति कर्हिचित् यद्यप्यसौ पार्श्वगतो रहो गतः तथापि तस्याङ्घ्रियुगं नवं नवं पदे पदे काविरमेद तत्पदात् छलापि यच्छ्रीर्न जहाति कर्हिचित् यद्यप्यसौ पार्श्वगतो रहो गतः तथापि तस्याङ्घ्रियुगं नवं नवं पदे पदे काविरमेद तत्पदात् छलापि यच्छ्रीर्न जहाति कर्हिचित् यद्यप्यसौ पार्श्वगतो रहो गतः तदापि तस्याङ्घ्रियुगं नवं नवं पदे पदे काविरमेत तत्पदाच्चलापि यच्छरीर्न जहादि गर्हिचित्. And sorry, Revati, in the second line, let that padat, there we'll put a pause, okay? So the ichi you remove and put a il. Okay. Tat padat, chalapi yachirna. Yachrirna, right? Shri. So, Yachrirna. yeah, shrirna, shri. Okay. Is that Chirna. chirna or na? Chirna or chirna? Chirna. Chirna. Na. Yeah. Just na, not na. Chirna. Shrirna. यद्यप्यसौ पार्श्वगतो रहो गतः तथापि तस्याङ्घ्रियुगं नवं नवं पदे पदे काविरमेद तत्पदात् चलापि यच्छ्रीर्न जहाति कर्हिचित्. நீங்க அந்த first word மட்டும் ஒரே ஒரு small correction. Parshva. I think you are saying a full sha there. இங்க parshava I heard. It's parshva. तत्यभ्यसौ पार्श्व. Yeah, correct. Okay. Evam nripanam kshiti bhara janmanam. So that im, put a comma. Next word starts with the a. Akshauhinibif parivritta tejasam. Vidhaya vairam shwasano, same thing. Ish. Shwasano yathanalam, comma. Mitho bhadeno parato nirayudah. Evam nripanam kshitibhara janmanam akshauhinibih parivritta tejasam vidhaya vairam shwasano yatanalam mitho vadeno parato nirayudah. एवं नृपाणां क्षिदिभारजन्मनाम् अक्षौहिणीभिः परिवृत्ततेजसां विधाय वैरं श्वसनो यथानलं मिथो वदेनो परतो निरायुधः एवं नृपाणां क्षिदिभारजन्मनाम् अक्षौहिणीभिः परिवृत्ततेजसां विधाय वैरं श्वसनो यथानलं मिथो वधेनो परतो निरायुधः एवं नृपाणां क्षितिपारजन्मनाम् अक्षौहिणीभिर्परिवृत्ततेजसां विधाय वैरं श्वसनो यथानलं वितोवतेनो परतो निरायुधः एवं नृपाणां क्षितिपारजन्मनाम् अक्षौहिणीभिर्परिवृत्ततेजसां विधाय वैरं श्वसनो यथानलं मितोवतेनो भरतो निरायुधः. Sa esha naralokesmin. We'll have two nas there. First put in naralokesmin, comma. Next word starts with the a. Avathirnas swamayaya reme stri ratna kutastho, comma. Bhagavan prakruto yatha. Sahesha naralokesmin avatirnas swamayaya reme stri ratna kutasto Bhagavan prakruto yata. स एष नरलोकेऽस्मिन् अवतीर्णः स्वमायया रेमे स्त्रीरत्नकूटस्थो भगवान् प्राकृतो यथा स एष नरलोकेऽस्मिन् अवतीर्णः स्वमायया रेमे स्त्रीरत्नकूटस्थो भगवान् प्राकृतो यथा स एष नरलोकेऽस्मिन् अवतीर्णः स्वमायया रेमे स्त्रीरत्नकूटस्थो भगवान् प्राकृतो यथा स एष नरलोकेऽस्मिन्
स एष नरलोकेऽस्मिन् अवतीर्णः स्वमायया रेमे स्त्रीरत्नकूटस्थो भगवान् प्राकृतो यथा. I'm just saying the 35, 34 and 35 meaning quickly, right? So 34 is kind of telling that, although you were nirayudaha, you, Krishna, did not carry any weapons. In the sense, Krishna did not participate actively in fighting in the Mahabharata war, but you were like a observer, really. But all the other people who, had enough military and enough prowess and chariots and elephants, everybody kept fighting, and they were all powerful enough that they kept fighting with each other. And you, Krishna, were just like a wind that was kind of sparked the fire, right? In the forest fire, the wind carries the fire. So you were like a wind which kind of sparked the fire between them, and you were not the stick or anything or the fuel to create the fire. However, the moment you came back to Dwaraka, and then like they said, Sahasranicha Shodasha, when you met your 16,000 wives, when you came there, you immediately transformed into like a normal human, like kind of behaving with them. So kind of with your Maya, you just did not act like a god, you were behaving like a very ordinary mortal, right? As you started spending time with the people of Dwaraka. So Uddama Bhava Pishunamala Valguhasa, put a plus. Vridavaloka Nihato Madanopi Yasam. So those two things come together. Sammuhya Chapam Ajahat Pramadottamastaha. So put a visarga there. Pramadottamastaha, visarga and comma. Yasyendriyam Vimatithum Kuhakair na Shekuhu. Uddhama bhava pishunamala valguhasa vridavaloka nihato madanopi yasam sammuhya chapamajahat pramadottamastaha yasyendriyam vimathitum kuhakairna shekuhu. ராஜேஷ் ஒரு குவிக்கா அது ஃபர்ஸ்ட் 2 லைன்ஸ் கொஞ்சம் ஒரு நிமிஷம் ரிப்பீட் பண்ண முடியுமா? உத்தாமல இருந்து அந்த உத்தாம பாவ பிஷுநாமல வல்குஹாச பிளஸ் व्रीडावलोक निहतो मदनोपि यासाम. Thank you. उद्दाम भाव पिशुनामल वल्गुहास व्रीडावलोक निहतो मदनोपि यासां सम्मुह्य चापमजहात् प्रमदोत्तमास्ताः यस्येन्द्रियं विमथितुं कुहकैर्न शेकुः. उद्दाम भाव पिशुनामल वल्गुहास व्रीडावलोक निहतो मदनोपि यासां सम्मुह्य चापमजहात् प्रमदोत्तमास्ताः यस्येन्द्रियं विमथितुं कुहकैर्न शेकुः. उत्तामभावभिसुनामलवल्गुहास व्रीडावलोकनिगतो मदनोऽपि यासां सम्मुह्य चापम् अजहात् प्रमदोत्तमास्ताः यस्येन्द्रियं विमथितुं कुहकैर्न शेकुः. उत्तामभावभिसुनामलवल्गुहास व्रीडावलोकनिगतो मदनोऽपि यासां सम्मुह्य चापम् अजहात् प्रमदोत्तमास्ताः यस्येन्द्रियं विमथितुं कुहकैर्न शेकुः. तमयं मन्यते लोको ह्यसङ्गमपि सङ्गिनम् आत्मौपम्येन मनुजं व्यापृण्वानं यतो बुधः. तमयं मन्यते लोको ह्यसङ्गमपि सङ्गिनम् आत्मौपम्येन मनुजं व्यापृण्वानं यतो बुधः. तमयं मन्यते लोको ह्यसङ्गमपि सङ्गिनम् आत्मौपम्येन मनुजं व्यापृण्वानं यतो बुधः. तमयं मन्यते लोको ह्यसङ्गमपि सङ्गिनम् आत्मौपम्येन मनुजं व्यापृण्वानं यतो बुधः. तमयं मन्यते लोको ह्यसङ्गम् अभिसङ्गिनम् आत्मौमं येन मनुजं व्यापृण्वानं यतो बुधः. तमयं मन्यते लोको ह्यसङ्गम् अभिसङ्गिनम् आत्मौमं येन मनुजं व्यापृण्वानं यतो बुधः. एतत्
Ishanam Ishasya. If you want, you can break it into 3 parts. Etad Ishanam Ishasya, comma. Prakriti stopi tadgunaihi na yujyate sadatmastaihi. So put the visarga and comma there. Sadatmastaihi. Next, on the top of the word yatha, the ir goes away. Yatha buddhis tadashraya. Etadishanamishasya prakritistopi tadgunaihi na yujyate sadatmastaihi yata buddhistadashraya. एतदीशनमीशस्य प्रकृतिस्थोऽपि तद्गुणैः न युज्यते सदात्मस्तैः यथा बुद्धिस्तदाश्रया एतदीशनमीशस्य प्रकृतिस्थोऽपि तद्गुणैः न युज्यते सदात्मस्तैः यथा बुद्धिस्तदाश्रया Is it yada buddhis tadashraya or tadashraya? Tadashraya. Also, you can break it if you want, or you can say it together. Tadashraya. Okay. Edatishanam ishasya prakritisto abitat gunaihi na yujyate satatmasataihi yada buddhis tadashraya. Second Edatishanam. line. Sorry, second line. Sadatmastaihi. Yeah. Sadatmastaihi. Okay. Edatishanam ishasya prakritisto abitat gunaihi na yujyate satatmastaihi yuda buddhis tadashraya. Yatha. I think you said Yuddha or something. After the Sadatmastaihi kapram. Yada Yatha buddhis tadashraya. Tam menire bala mudhaha, comma, strainam chanu vratam raha apramana vido bhartuhu. So that re that is there coming later, you first put the visarga, comma, bhartuhu, comma. Next word becomes Ishwaram mathayo yatha. Tam menire bala mudhaha strainam chanu vratam raha apramana vido bhartuhu Ishwaram matayo yatha. तं मे निरे बलामूढाः स्त्रैणं चानुव्रतं रहः अप्रमाणविदो भर्तुः ईश्वरं मदयो यथा तं मे निरे बलामूढाः स्त्रैणं चानुव्रतं रहः अप्रमाणविदो भर्तुः ईश्वरं मदयो यथा तम्मे निरेयफला मूढाः स्त्रैणं चानुव्रतं रहः अप्रमाणवितो भर्तुः ईश्वरं मतयो यथा तम्मे निरेपला मूढाः स्त्रैणं चानुव्रतं रहः अप्रमाणवितो भर्तुः ईश्वरं मतयो यथा इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां प्रथमस्कन्धे नैमिषीयोपाख्याने श्रीकृष्णद्वारकाप्रवेशो नाम 11 इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां प्रथमस्कन्धे नैमिषीयोपाख्याने श्रीकृष्णद्वारकाप्रवेशो नाम 11 Say Mine is twice or exactly One time is not okay. the same way. I Hmm. have Srimad Bhagavate Mahapurane Paramahamsyam Samhitayam Pratamaskante Ego Dasodhyayah அவ்வளவுதான் இருக்கு. Okay, you can just add that Naimishiyopakyane, which comes in every chapter end, right? Naimishiyopakyane, Shri Krishna Dwaraka Pravesho. Okay. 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 ராஜேஷ் லாஸ்ட் வார்த்தை வந்து நைமிகா தசோத்யாய தானே சொல்லணும் or வேற ஏதாவது மாத்திக்கணுமா? நாம ஏகாதசோத்யாய. But the நாம and a வந்து becomes நாமைகாதசோத்யாய. நாம ஏகாதசோத்யாய. நாம ஏகாதசோத்யாய. It will be easier to say. That's all. Okay, perfect. Thank you, Rajesh. Hare नमः श्री हरे Shri नमः Namaha, श्री हरे Shri नमः Namaha. गोपिका जीवन स्मरणं गोविंदा गोविंदा सद्गुरुनाथ महाराज की जय अंगेन वाचा मनसेन्द्रियैर्वा बुद्ध्यात्मना वा प्रकृते स्वभावात् करोमि यत् सकलं परस्मै नारायणायेति समर्पयामि.
Thank you everyone. Thank you so Thanks much, for Rajesh. accommodating Thank this. you for having this Thank class. you, Thank you. Rajesh. Thank you. Thank you, Rajesh. Bye. Thank you, Rajesh. Bye. Have a great